श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 35 सर्गः। तेन शङ्खविमिश्रेण भेरीशब्देन राघवः उपयाति महाबाहुः रामः परपुरञ्जयः। तं निनादं निशम्याथ रावणो राक्षसेश्वरः मुहूर्तं ध्यानमास्थाय सचिवान् अभ्युदैक्षत। अथ तान् सचिवांस्तत्र सर्वान् आभाष्य रावणः सभां सन्नादयन् सर्वाम् इत्युवाच महाबलः। जगत्सन्तापनः क्रूरः गर्हयन् राक्षसेश्वरः तरणं सागरस्यापि विक्रमं बलसञ्चयम् यदुक्तवन्तो रामस्य भवन्तस्तन्मया श्रुतम्। भवतश्चाप्यहं वेद्मि युद्धे सत्यपराक्रमान् तूष्णीकान् ईक्षतोऽन्योन्यं विदित्वा रामविक्रमम्। ततस्तु सुमहाप्राज्ञः माल्यवान्नाम राक्षसः रावणस्य वचः श्रुत्वा मातुः पैतामहो ब्रवीत्। विद्यास्वभिविनीतो यः राजा राजन्नयानुगः सशास्ति चिरमैश्वर्यम् अरींश्च कुरुते वसे। सन्दधानो हि कालेन विगृह्णंश्चारिभिः सह स्वपक्षवर्धनं कुर्वन् महदैश्वर्यमश्नुते। हीयमानेन कर्तव्यः राज्ञा सन्धिः समेन च न शत्रुम् अवमन्येत ज्यायान् कुर्वीत विग्रहम्। तन्मह्यं रोचते सन्धिः सह रामेण रावण यदर्थम् अभियुक्ता स्म सीता तस्मै प्रदीयताम्। यस्य देवर्षयः सर्वे गन्धर्वाश्च जयैषिणः विरोधं मागमस्तेन सन्धिस्ते तेन रोचताम्। असृजत् भगवान् पक्षौ द्वावेव हि पितामहः सुराणाम् असुराणां च धर्माधर्मौ तदाश्रयौ। धर्मो हि श्रूयते पक्षः ह्यमराणां महात्मनाम् अधर्मो रक्षसां पक्षः ह्यसुराणां च रावण। धर्मो वै ग्रसते धर्मम् ततः कृतमभूद्युगम् अधर्मो ग्रसते धर्मम् ततस्तिष्यः प्रवर्तते। तत्त्वयाचरता लोकान् धर्मो विनिहतो महान् अधर्मः प्रगृहीतश्च तेनास्मद्बलिनः परे।
स प्रमादाद्विवृद्धस्ते धर्मोऽभिग्रसते हिनः विवर्धयति पक्षञ्च सुराणां सुरभावनः विषयेषु प्रसक्तेन यत्किञ्चित्कारिणा त्वया ऋषीणाम् अग्निकल्पानाम् उद्वेगो जनितो महान् तेषां प्रभावः दुर्धर्षः प्रदीप्त इव पावकः तपसा भावितात्मानः धर्मस्यानुग्रहे रताः मुख्यैर्यज्ञैर्यजन्त्येते नित्यं तैस्तैर्द्विजातयः जुह्वत्यग्नींश्च विधिवत् वेदांश्चोच्चैरधीयते अभिभूय च रक्षांसि ब्रह्मघोषान् उदैरयन् दिशोऽपि विद्रुताः सर्वाः स्तनयित्नुरिवोष्णगे ऋषीणाम् अग्निकल्पानाम् अग्निहोत्रसमुत्थितः आदत्ते रक्षसां तेजः धूमो व्याप्य दिशो दश तेषु तेषु च देशेषु पुण्येष्वेव दृढव्रतैः चर्यमाणं तपस्तीव्रं सन्तापयति राक्षसान् देवदानवयक्षेभ्यः गृहीतश्च वरस्त्वया मानुषा वानरा रुक्षाः गोलाङ्गोला महाबलाः बलवन्त इहागम्य गर्जन्ति दृढविक्रमाः उत्पातान् विविधान् दृष्ट्वा घोरान् बहुविधांस्तथा विनाशम् अनुपश्यामि सर्वेषां रक्षसामहम् खराभिस्तनिता घोराः मेघाः प्रतिभयङ्कराः शोणितेनाभिवर्षन्ति लङ्कामुष्णेन सर्वतः रुदतां वाहनानां च प्रपतन्त्यस्रबिन्दवः ध्वजाध्वस्ता विवर्णाश्च न प्रभान्ति यथा पुरा व्याळा गोमायवो गृध्रा वास्यन्ति च सुभैरवम् प्रविश्य लङ्काम् अनिशम् समवायांश्च कुर्वते कालिकाः पाण्डुरैर्दन्तैः प्रहसन्त्यग्रतः स्थिताः स्त्रियः स्वप्नेषु मुष्णन्त्यः गृहाणि प्रतिभाष्य च गृहाणां बलिकर्माणि स्वानः पर्युपभुञ्जते खरागोषु प्रजायन्ते मूषिकानकुलैः सह मार्जाराद्वीपिभिः सार्धम् सूकराः शुनकैः सह किन्नरा राक्षसैश्चापि समीयुर्मानुषैः सह पाण्डुरा रक्तपादाश्च विहङ्गाः कालचोदिताः राक्षसानां विनाशाय कपोता विचरन्ति च
वीचीकूचीति वास्यन्त्यः शारिका वेश्मसु स्थिताः पतन्ति ग्रथिताश्चापि निर्जिताः कलहैषिणः पक्षिणश्च मृगाः सर्वे प्रत्यादित्यं रुदन्ति च कराळो विकटो मुण्डः परुषः कृष्णपिङ्गळः कालो गृहाणि सर्वेषां काले कालेन्ववेक्षते एतान्यन्यानि दुष्टानि निमित्तान्युत्पतन्ति च ज्ञात्वा प्रधार्य कार्याणि क्रियतामायति क्षमम् विष्णुं मन्यामहे रामम् मानुषं रूपमास्थितं न हि मानुषमात्रोऽसौ राघवो दृढविक्रमः येन बद्धः समुद्रस्य ससेतुः परमाद्भुतः कुरुष्व नरराजेन सन्धिं रामेण रावण इदं वचस्तत्र निशम्य माल्यवान् परीक्ष्य रक्षोऽधिपतेर्मनः पुनः अनुत्तमेषूत्तमपौरुषो बली बभूव तूष्णीं समवेक्ष्य रावणम् इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 35 सर्गः।